सर्वेभ्यो नमो नमः। संस्कृत भारती पूर्वोत्तर भारत द्वारा संस्कृत पत्राचार द्वारा संस्कृत शिक्षण योजना चलति। संस्कृत भारतीयाः अनेके आयामः सन्ति। तेषां मध्ये एकः आयामः पत्राचार द्वारा संस्कृत शिक्षणम्। अस्माकं दक्षिण आसाम प्रांते पत्राचार द्वारा संस्कृत शिक्षण योजना चलति। प्राय शताधिक जनाः भागग्रहणं कृतवन्तः। काछाड़, करीमगंज, हाइलाकान्दि, त्रिपुरा, दिमा हसाव, मणिपुर मध्ये अपि चलति। एकैशीय पत्राचार द्वारा शिक्षण योजनायाः प्रथमस्तरः अस्ति प्रवेशः, द्वितीयस्तरः अस्ति प्रवेश परिचयः, तृतीयस्तरः शिक्षा, चतुर्थस्तरः कोविदः। प्रत्येकस्मिन् स्तरे परीक्षानन्तरं प्रमाणपत्रं लभ्यते। षट्मास निमित्तमेव स्तरः अस्ति। केवलं त्रिंशत् रूप्यकं व्ययं कृत्वा षण्मासे संस्कृतेन वक्तुं शक्यते। येषां पार्श्वे समयः नास्ति, गृहे उपविशति अवसर प्राप्तजनाः, चाकरीजीवी, व्यवसायी, सर्वे अपि अस्मिन् अस्यां योजनायां भागग्रहणं कर्तुं शक्नुवन्ति। बहु सरल उपायेन शिक्षणयोजना चलति। गृहे उपविश्य पठनं सर्वं कृत्वा अन्तिमे षण्मासे अन्ते परीक्षा दातव्यम्। तत्र शब्दज्ञानं प्रथमतः वर्णज्ञानतः वाक्यनिर्माणपर्यन्तं सुभाषितं सर्वं सरल उपायेन संस्कृत सम्भाषणकौशल दर्शनम् अपि चलति। तो आगच्छामः, सर्वे मिलित्वा पत्राचार संस्कृतशिक्षणयोजनायाम् अंशग्रहणं कुर्मः, संस्कृते सम्भाषणं कुर्मः, समग्रविश्वे पत्राचारद्वारा संस्कृतशिक्षणयोजना चलति। अस्माकं प्रान्ते प्रत्यक्षमिन् गृहे गृहे संस्कृतभाषा प्रचारप्रसारार्थं पत्राचारस्य प्रयोगं कुर्मः इति।